चण्डिकायै नमः। ॐ दुर्गादेव्यै नमः। ध्यानम्। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणता स्मृतां ध्यात्वा देवीं पञ्चपूजां कृत्वा प्रणम्य च आधारस्थाप्य मूलेन स्थापय तत्र पुस्तकान् रोगानशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टं त्वामाश्रितानां न विपन्ननराणां त्वामाश्रितायाश्रितां प्रियन्ते या श्री स्वयं सुकृतिनां भवने सुलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवी विश्वं। महालक्ष्मी नमः। ध्यानं समर्पयामि पूजयामि नमस्करोमि। अथ कीलकम्। ॐ अस्य श्रीकीलकमन्त्रस्य शिवर्षिः अनुष्ठुछन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशतीपाठं गत्वेन पाठे वियोगः। ॐ नमस्सन्निकाये मार्कण्डेय उवाच। ॐ शुद्धज्ञानदेहाय त्रिवेदितव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्थधारिणे सोमिः सर्वमेतद्विजानीयां यन्त्रणामभिकीलकान् सोऽपि क्षेममाप्नोति जनाभ्यां यति सत्तां चाप्यतत्परः सिद्ध्यन्तु चारणनादीनि वस्तूनि सकलान्यपि एतेन स्तुतं देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जापेन सिद्ध्येत सर्वमुच्चाटनादिकं समग्रण्यापि सिद्ध्यन्ति लोकसङ्कामिमहरः कृत्वा निमन्त्रयामास सर्वमेवामिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न च पुण्यस्य तं यथावन्नियन्त्रणां सोऽपि क्षेममाप्नोति सर्वमेवं न संशया कृष्णायं वा चतुर्दश्यामष्टाम्यं वा समाहितं ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विद्ययेनां नित्यं जपति सस्फुटां सा सिद्धसहगणा सोऽपि गन्धर्वो जायते नरः न चैवप्यस्तस्य भयं क्वापि अजायते नापमृत्युवसंयाते मृत्युमोक्षमवाप्नुयात् यत्वा प्राप्य कुर्वीता न कुर्वाणो विनिश्यते ततो यत्तेन सम्पन्नमिदं प्रारभ्यते बुधिः सौभाग्यदि यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जाप्यमानेऽस्मिन् स्तोत्रे सम्पतिरुचकैः भवत्येव समग्रापि ततः प्रारब्धमेव तत् ऐश्वर्याय प्रसादेन सौभाग्यरोग्यसम्पदः शत्रुहानि परोमोक्षस्तु यतेषा न किञ्जनिः। ओमिति देव्याकीलकं स्तोत्रं सम्पूर्णम्। ॐ नमः चण्डिकायै नमः। दुर्गा माता की